श्री भगवानुवाच हन्तते कथयुस्यामि दिव्यात्मा विभूतयः प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे श्लोक को modulo श्री भगवानुवाच हन्तते कथयिष्यामि हन्तते ते, कथ ते, ते दीर्घ कथयिष्यामि कथयिष्यामि ई मेले आघात चरणदक कोने मी ह्रस्व हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः मन्दे नोडोण प्राधान्यतः कुरुश्रेष्ठ प्राधान्यतः विसर्गद उच्चारणे इ अर्धखरिति मे कुरुश्रेष्ठ आघात मेले गमन रु मते श्रे मेले आघात कुरुश्रेष्ठ ो नास्तो नान अर्धस अर्धत पूर्ति य य ये आघात नास्तो विस्तरस्य मे विस्तरस्य आघात मेले गमन को मे दीर्घ नास्तो विस्तरस्य मे नोडोण पूर्तिश्लोक श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च अहमात्मा गुडाकेश अहमात्मा सर्वभूता, सर्वभूता भूता एरडो दीर्घ सर्वभूता शयस्थितः यमिले आघात शयस्थितः अहमादिश्च मध्यञ्च अहमादिश्च मा दीर्घ मे दि दी मेले आघात अहमादिश्च मध्यञ्च भूतानामन्त एव भूताना मूर् अक्षर दीर्घ भूतानामन्त एव च नोडोणा पूर्ति श्लोक अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च च भूतानामन्त एव च आदित्यानामहो विष्णुर्ज्योतिषां रविरंशुमान् ಮಸ್ಮಿ ನಕ್ಷತ್ರ ಮಹಂ ಶಶಿ ಆದಿತ್ಯ ದೀರ್ಘಸ್ವರ ಆ ದೀನದ ಶ್ಲೋಕ ಪ್ರಾರಂಭ ಆದಿತ್ಯ ನಮೌ ಮಹೌ ಇಲ್ಲಿ ಅನುಸ್ವಾರದ ಉಚ್ಚಾರಣೆ ನಾಸಿಕಾವ ರೀತಿ ಬರಬೇಕು ಆದಿತ್ಯ याना महाविष्णुर् विष्णुर् ज्योतीशाम इलिज्जो ಅಂತ ಇಲ್ಲ ಜಾ ಅಧಿಕ ಯೋ ಸೇರಿ ಜಿಯೋ ಜಿಯೋತಿಶಾಂ ರವಿರೌ슈ಮಾನ್ ರವಿರೌ슈 ರೌ슈ಮಾನ್ मरीचिर् मरुतामस्मि मरीचिर् मरीचिर् अधिक मरुता ता दीर्घ मरुता अधिक मस्मि मेले आघात मी रस्व मस्मि मूर चरण मे मरीचिर् नक्षत्रहम शशि नक्षत्राण नक्षत्रा न मे क्ष मेले आघात नक्षत्राण मह नोड़ो पूर्ति श्लोक मत मूल गीत प्रकार आदि त्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं